Om Asmadgurubhyo Namaha. Hari Ashtakam, a beautiful Vedic hymn that express the purity, glory and uniqueness of the two beautiful letters Paramatma Shri Hari, and also proclaim the glory of the Supreme Lord Hari. The Puranas and Itihasam and many other Hindu scriptures have described the glory of the Supreme Lord Shri Hari in many ways. We can know the glory of Shri Hari very specifically in these 8 verses of Hari Ashtakam. Through this Hari Ashtakam, Patanam, Shravanam, we can attain good devotion and concentration in our minds. May the grace of the Supreme Lord Shri Hari also be with us in all kinds of difficult times. Jai Shrivanarayana. अस्मद्गुरुभ्यो नमः। हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः, अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः। स गङ्गा स गया सेतुः, स काशी स च पुष्करम्। जिह्वाग्रे वर्तते यस्य हरिरित्यक्षरद्वयम्। वाराणस्यां कुरुक्षेत्रे नैमिषारण्यमेव च, यत्कृतं तेन येनोक्तम् हरिरित्यक्षरद्वयम्। पृथिव्यां यानि तीर्थानि पुण्यान्यायतनानि च, तानि सर्वाण्यशेषानि हरिरित्यक्षरद्वयम्। गवां कोटिसहस्राणि हेमकन्यासहस्रकम्, दत्तं स्यात्तेन येनोक्तम् हरिरित्यक्षरद्वयम्। अश्वमेधैर्महायज्ञैर्नरमेधैस्तथैव च, इष्टं स्यात्तेन येनोक्तम् हरिरित्यक्षरद्वयम्। प्राणः प्रयाणपाथेयम् संसारव्याधिनाशनम्, दुःखात्यन्तपरित्राणम् हरिरित्यक्षरद्वयम्। बद्धः परिकरस्तेन मोक्षाय गमनम् प्रति, सकृदुच्चारितम् येन हरिरित्यक्षरद्वयम्। हर्यष्टकमिदम् पुण्यम् प्रातरुत्थाय यः पठेत्, आयुष्यम् बलमारोग्यम् यशो वृद्धिः श्रियावहम्। प्रह्लादेन कृतम् स्तोत्रम् दुःखसागरशोषणम्, यः पठेत् स नरो याति तद्विष्णोः परमम् पदम्।